देवा देवता बृहस्पते वदेन्द्रो देव वरुणो देवता बृहद्स्वामरुतः वृषणिमातरः सुभञ्जावानो विदते सुजगमयः यज्ञेर्जिह्वामनवः सोरचक्षसो विश्वेनो देवाय वसागमन्यः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः असिरैरङ्गे दृष्ट्वाग्वंसचण ध्रियसे महि देवहितं जदायुः शतमिन्न शरदो वन्ति देवा जक्रान चक्राजरसन्तनूनां पुत्रासो यत्र पितरो भवन्ति मान मध्यारिर्खिता योगन्तोः अदितिर्ध्योरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवाय अदितिः पञ्चजना अदितिर्जात्ममदितिर्जनित्वं माध्योः शान्तिरन्तरिक्षगं पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः समीहसे यतो नो अभयं कुरु सन्न्यः कुरु प्रजाभ्यो भयन्यः पशुभ्यः गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम याहमजानि कृपदम् त्वमजासि कृपदं मायम्बेऽम्बिकेयं बालिके नमानयधिकसण ससुदृकः सुभद्रिका काम्बेलवासिनीं सिद्धिबुद्धिसहितार्थ श्रीमणगणाधिपतये नमः। लक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। वाणीरणगर्भेभ्यां नमः। सचिपुरन्द्राभ्यो नमः। माता पिता पितृचरण कमलेभ्यो नमः। इष्ट देवताभ्यो नमः। कुल देवताभ्यो नमः। ग्राम देवताभ्यो नमः। स्थान देवताभ्यो नमः। वास्तु देवताभ्यो नमः। एतद् कर्मप्रधान देवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। सिद्धि बुद्धि सहितार्थ श्री मणगणाधिपते नमः। श्री गुरुचरण कमलेभ्यो नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वर गुरुर्साक्षात् ब्रह्म तस्मै श्री गुरुवे नमः। अखंड मंडलाकारं व्यापतं येन चराचरं तत्पतं दर्शितं येन तस्मै श्री गुरुवे नमः। श्री गुरुचरण कमलेभ्यो नमः। सोमकस्य गजन्तस्य कपिलो गजकर्णकः लम्बोदरस्य विकटो विघ्ननाशो विनायक धूम्रकेतो गणाध्यक्षो भालचन्द्रो गजानन द्वासेतानि नामानि अपणेषु विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नः जायते। शुक्लां वरदनं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये अभिशेषसिद्ध्यर्थं भोजितो यसुरासुरे सर्वविघ्नतस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते। सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलम् येषां जयस्तु भगवान् मङ्गलाय तनो हरि। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीस्वते ते गुरुगमस्मरामि। लाभस्ते साम जयस्ते साम कुतस्ते साम पराजय येषां हृदयबलश्यामो हृदयस्थो जनार्दन। यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धर तत्र श्रीवीर्यो भूति दुर्वाणीति मतिर्मम। अनन्यां चिन्तयन्तो मां ये जना परिपालके तेषां नित्याभियुक्तानां योगक्षेमं वहामहम्। अस्मृते सकलकल्याणं वाचनं यत्र जायते। पुरुषं तमजं नित्यं व्रजामि शरणं गतं सर्वेष्वारम्भकार्येषु त्रयस्त्रिभुवनेश्वरे देवादि सन्तु न सिद्धि ब्रह्मे साञ्जनार्दन विशेषं मानवं दण्डवाणी च भैरवं वन्दे कासिं गुयां गङ्गा भवानी मणिकर्णिकां वक्रतुण्ड महाकाय सूर्यकोटे समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सिद्धि बुद्धि सहितार श्री मणगणाधिपते नमः। आइए। स्वस्ति संकल्प। हाँ, हाथ में फूल ले लीजिए, सुपारी ले लीजिए, चावल ले लीजिए, दुर्वा ले लीजिए, पैसा ले लीजिए। ओम शुक्लां ब्रह्म विचार सार परमा माध्यम जगद्व्यापिनी पुस्तकधारे भयदान्तकारापहमस्त स्फटिक मालिकां विद्यते पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बोधे प्रदां शारदां। बोलिए ओम विष्णु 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 श्रीमद् भगवतो महावृषस्य विष्णु राज्ञा परवर्त मानस्य आहनि द्वितीये पहरार्धे श्री श्वेत वाराह कल्पे वैवस्वत मणवंतरे अष्टाविंशति तमे कलयुगे कलि प्रथम चरणे भूलोके भारतवर्षे भारतखंडे आर्या वर्तैक देशांतर गते पुण्यक्षेत्रे गुजरात मंडमंडला स्थित गांधीनगर रंगमंच स्थाने भागीरथी गंगा यमुना दिग्भागे शुभ संवत्सरे 2013 नामावदः संवत्सरे मासाणां मासोत्तमे मासे उत्तमे चैतमासे शुक्लपक्षे पंचम्यां तिथौ अद्दिने चंद्रवासरा नितायां काश्यप गोत्र उत्पन्नोहम। अपना नाम ले लिए। बोली सपत्नी को हम, अब बोली सपति हम, दोनों बोली सपुत्रो हम, सपुत्रियो हम, सबांधवो हम, सकुटुम्बो हम, ससमाजो हम, बिहार सांस्कृतिक मंडल समाजो हम, मम आत्मनः श्रुति स्मृति पुराणोक्त पुण्यफल प्राप्ति कामः कायिक वाचिक मानसिक ज्ञाता अज्ञात सकल दोष दूरी करणार्थम मम गृहे मम व्यापारे मम परिवारे मम समाजोहम सुख शांति ऐश्वर्य प्राप्ति प्रचुर व्यापार प्राप्ति प्रचुर लक्ष्मी प्राप्ति ओ प्राप्त लक्ष्मी प्राप्त्यर्थम चिरकाल संरक्षम दैहिक दैविक भौतिक त्रिविध ताप निवृत्ति अर्थम आयु आरोग्य ऐश्वर्यादि वृद्ध्यर्थम च आध्यात्मिकताप आधिदैविकताप आदिभौतिक त्रिविध ताप निवृत्ति अर्थम मम सपरिवारस्य जन्मकुंडल्यां वर्षकुंडल्यां ग्रहकुंडल्यां गोचरकुंडल्यां लग्न चतुर्थ अष्टम द्वादश क्रूर ग्रह शांति हेत्वर्थम 3 7 11 शुभ ग्रह प्राप्त्यर्थम महादशा अंतर्दशा प्रत्यंतर्दशा सूक्ष्मदशा मध्ये क्रूर ग्रह दोष निवृत्ति हेत्वर्थम मम जनपत्र्यादि मध्ये अरिष्ट ग्रह वक्री ग्रह मार्गी ग्रह अस्त ग्रह दोष निवृत्ति हेत्वर्थम अस्मिन् दिवसे पंचम दिवसे दुर्गा सप्तशती पाठ त्रिब्राह्मण द्वारा कर्मणि सांगता सिद्ध्यर्थे नवचंडी चित्रपट प्रतिमा बोली मूर्तये स्थापित कर्म कर्मणि सांगता सिद्ध्यर्थे तत्रादो आवाहित देवानां गणपति देवता वरुण देवता मोदादि षड विनायक देवता षोडश मातृका देवी सूर्यादि नवग्रहादि मंडलस्य देवता सप्तघृत मातृका देवी क्षेत्रपाल मंडलस्य देवता चतुष्षष्टि योगिनी मंडलस्य देवी सर्वतोभद्र मंडलस्य देवता कुल देवी देवता रक्षा विधान ब्राह्मण पूजन अर्चन संकल्पम महम करिष्ये कारिष्ये। वहीं चढ़ा दिया गणेश जी पर। ओम जजाग्रतो दोरमुदयति देवं तदसौतस्य तथैवैति दूरंगमं ज्योतिगां ज्योतिरेकं तन्मे मनः शिव संकल्पमस्तु। सत्या सजवाणी काम रस्तो गणेश जी का ध्यान कीजिए। फूल ले लिए हस्ते पुष्प आदाय। ओं हरि ओम गणानां त्वा गणपति गं हवामहे प्रियाणां त्वा प्रियपति गं हवामहे निधीनां त्वा निधिपति गं हवामहे। सोममे आहमजानि कृपदमातमजासि कृपदं मायं वेयं विकेयं बालिकेन मानयति कसनः सुसदृकाः सुभद्रिकां कां पीलवासिनीं सिद्धि उद्दिशेतात् श्रीमणगणाधिपते नमः। गणेश जी पर चढ़ा दीजिए, सामने वाले गणेश जी पर। हाँ, फिर फूल ले लीजिए। वो गणेश जी के ध्यान की। ओम नमो गणेभ्यो गणपति वसवो नमो नमो व्रातेभ्यो व्रातपति वसवो नमो नमो कृषेभ्यो कृषपति वसवो नमो नमः विरूपेभ्यो विश्वरूपे वसवो नमो नमः। ओम बोधादि घट विनायक देवताभ्यो नमः। ध्यान पुष्पम समर्पयामि। सामने छोड़ दीजिए। फिर फूल ले लिए, दोनों कलश का ध्यान करिए। ओम तद्वायामे ब्रह्मणा वन्दमानो धासासे जजमानो हविर्वह्येमानो वर्णे हवोदरसगं समानयायो प्रमुखे अस्मिन् कलशं साङ्गं सपरिवारं सायुधं सशक्तकं आवाहयामि स्थापयामि पूजयामि। अपां पतिवरुणाय नमः। दोनों कलश पे डाल दिए। चार चार बार जल से स्नान करें। 4 बार ये गणेश जी को, फिर सामने चावल वाला गणेश जी को, उसके बाद 4 बार कलश पर। ॐ पञ्चनद्यः सरस्वतीमपयन्तु स्रोतसः सरस्वती तु पञ्चदासो देशे भवसरितां सुधवालः सर्वसुधवालो मणिवालस्त्वयास्विना श्वेता श्वेताक्षोरुणस्ते रुद्राय पशुपते कर्णाजामाय वलिता रौद्राणभोरूपाः पार्जन्याः। ॐ वसोः पवित्रमसे सतधारं वसोः पवित्रमसे सतधा सविता पुनात वसोः पवित्रेण सतधारेण सुत्वा कां दुक्षः। चलिए ॐ गन्धद्वारां द्वादशानि द्विष्टां करीश्वरीमीश्वरीं सर्वभूतानां तां पवे श्रियं। चावल छोड़ दिए। हस्ताक्षस्रष्टा कुंकुमा च सुशोभितानि गृहाणां परमेश्वर हे। ॐ नमो विद्मने च कवचने च नमो वर्मणे च वर्धने च नमः सुधाय सुसेनाय च नमः दूधुम्ब्याय च अनन्याय च कृष्णवे नमः। काण्डात् काण्डात् प्रोरन्ते परुखा परिसरीये वानो दुर्वे वृतिसहस्रेण शतेन च अवीरं च गुलालं च चोवाचन्दनमेव च अवीरेणाच्युतो देव शान्ते प्रयच्छ मे। सिन्दूरं सुवर्णं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यतां। त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव वन्दनात् मृत्युर्मोक्षीयमामृतात् मृत्युर्मोक्षीयमामृतात्। दुर्पतं जोस्मन् दुर्पतितं दुर्पचं वयं दुर्वामः देवानामसि वनितमगुं सनितमं बभृतमं जुष्टतमं देवहोतमं। ॐ वनस्पतिर्सोद्भूतो गण्डाद गण्डहोत्तमा आग्रेय सर्वदेवानां धूपोऽयं प्रतिगृह्यतां। दीपक केवल कर दिया। ॐ चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत श्रोतार्थ वायुः च मुखादग्निरजायत। ओम नाभ्यासेदन्तर्षगुंसे श्रोद्योः समृततापद्भ्याम्बो मृदिता श्रोत्रा तथा लोकान् कल्पयन्। इसी पर एगो उसी पर रखिए, दोनों चढ़ाइएगा ना, उसमें चढ़ाइए। हाँ, दोना में एगो रखिए, पान पत्ता डालिए, पान पत्ता डालिए वहाँ गणेश जी के सामने, गणेश जी लेने। अच्छा, खाली फले खिलाएंगे, पान पत्ता रखिए। हाँ बस बस, चलिनाव्यायासेदान्तरिक्षकं शेषोध्योः संवृतताकृद्भ्यां भूमृदिसा श्रोता तथा लोकान् कल्पयन्य फलेन फलितं सर्वं त्रैलोक्यं सजराजनं तस्मात्प्रदानेन पूर्णा सन्तु मनोरथ। जल गिरा दीजिए, जल गिरा दिए। भोजनान्ते आचमन्यं जलं श्रुव्याम ताम्बूलं भुङ्गीफलं दक्षिणाद्रव्यं समर्पयामि। हिरण्यगर्भः समवर्तदाग्रे भूतजातः सदाधारं मृदुवेद्यां ते मा कृष्ण देवाय विकाव्यते मा। हिरण्यगर्भः समवर्तदाग्रे भूतस्य जातः प्रतिरेकया से सदाधार पृथिव्यां देवां तस्मै देवाय हविकाविदेम। रक्ष रक्ष गणाध्यक्ष रक्ष त्रैलोक रक्षक भक्तानां भयंकर्ता त्राता भववार्धना द्वे मातुर कृपा सिन्धो षण्मातुरग्रज प्रभो वरदस्ताम्बरं देहि वाञ्छितं वाञ्छितार्थद वाञ्छितं वाञ्छितार्थद। बोलिए अनेन सफल अर्घेण फलदोऽस्तु वरदोऽस्तु सदा मम श्री गणेशाम्बिका भ्यां नमः। विशेष अर्घं समर्पयामि। डाली थोड़ा थोड़ा। ओं नमो गणेभ्यो गणपतिभिः नमो नमो व्रातेभ्यो व्रातपतिभिः नमो नमः कृशेभ्यो कृशपतिभिः नमो नमः विरूपेभ्यो विश्वरूपेभ्यो नमो नमः। हाँ, अब वो जल लेकर आंख में लगा लीजिए। ओम, हाँ चलिए हाथ धो लीजिए, दोनों चूड़ी भी लगा लीजिए। हाँ चलिए हाथ धो लीजिए। हाथ धो करके फूल लेकर के गणेश जी से प्रार्थना कीजिए। ओम विघ्नेश्वराय वरदाय सुरप्रियाय लंबोदराय सकलाय जगद्धिताय नागाननाय सचयाज्ञ विभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। या श्री स्वयं सुकृतिना भवनेश्वलक्ष्मी पापात्मनां कृतधियां हृदये सुबुद्धि श्रद्धा सतां कुलजना प्रभवसलज तां त्वां नता स्वपरिपालय देव विश्वम्। अन्य पूज्य श्रीमन्गणाधिपते नमः। रिद्धि सिद्धि शुभ लाभ सहितार्थाय प्रियंताम नमः। प्रेम से बोलिए गणेश जी महाराज की जय। फिर फूल ले लीजिए। मोदादि खंड विनायक देवता का ध्यान कर लिए। लंबोदरम परम सुंदरमेकदंत पीतांबरम त्रिनयनम परमं पवित्र उद्यो दिवाकर निभोजलकांत कांतम विघ्नेश्वरम सकल विघ्नहरम नमामि। अपाम पति मोदादि खंड विनायक देवता प्रियंताम नमः। सौ प्रसन्नो भव वरदो भव सर्वदा। फिर फूल ले लिए, कलश के प्रार्थना कर लिए। ओम नमो नमस्ते स्फटिक प्रभाय सोसे त्वहार यशोमंगलाय सुपासहस्ताय जशासनाय जलाधिनाथाय नमो नमस्ते। बोले वासुवाणी नमस्तुभ्यं पद्मिनी जीव नायक यावत् पूजां करिष्यामि तावत्त्वं सन्निधो भवः। अपांपति वरुण देवता भ्यो नमः। शंग कुबेर देवता प्रियंताम नमः। सौप्रसन्नो भव वरदो भव सर्वदा। प्रेम से बोलिए वरुण भगवान की जय, कुबेर भगवान की जय। एक एक बार जल गिरा दिए सभी जगह। मंगलम भगवान विष्णु मंगलम गरुड़ध्वज मंगलम पुंडरीकाक्ष मंगलायस्तनो हरि। चलिए 16 देवी के खोरस मात्र का ध्यान कीजिए। ओम वेदो धाम सम प्रभा मृगपते स्कंदास्थितां भीषणां कन्या बेकरबालखेटविलसा नासाभिरासेवितां हस्ते चक्रगदासिकेटभिषिका चापं गुणां तर्जनी बिभ्राणामणलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। गौरी पद्मासजी मेघा सावित्री विजया जया देवसेना स्वाहा सोदा मातरो लोकमातरा हृष्टि पुष्टि तथा तुष्टि आत्मना कुलदेवता गणेशेनाधिकाय तब पूजत षोडश। मातृका दिव्य ध्यान पुष्पम समर्पयामि। फिर फूल ले लिए, नवग्रह देवता का ध्यान कर लिए, सूर्य भगवान के पहले ध्यान कर लिए। ओम आकृष्णेन रसा वर्तमानो निवेशयन्नामृतमृतं च हिरण्येन सविता रथेन देवो यानि भुवनानि पश्य ब्रह्म मुरारे त्रिपुरान्तकारे भानो शशे भूमिशतो बुधस्य गुरु शुक्र शनि राहु केतव सर्वे ग्रहा शान्तिकरा भवन्तु। सूर्यादि देवताभ्यो नमः। ध्यान पुष्पं समर्पयामि। फिर चार चार बार जल से स्नान करें, चार बार इधर चार बार उधर। ओं वादिवादि सर्व्यामि हस्तर्घं सर्व्यां मुखे आचमनं सर्व्यामि सर्वांगे स्नानं समर्पयामि। गन्धकद्वारां द्वादशानि दुष्टां करीश्वरं विश्वरं सुतानां तां योपवेश्यम्। ॐ नमः संभवाय च मयोवाय च नमः शंकराय च महेश्वराय च नमः शिवाय च शिवतराय च। ये दोनों प्रसाद छोड़ दीजिए। सुगंधे पुष्पवर्धनम उर्वारुकमिव बन्धनात् मृत्योर्मोक्षीयमामृतात्। दोनों प्रसाद छोड़ दिए, एगो इधर वाला एगो उधर वाला। हाँ नाभ्यायासि सदृगं शिष्यो देव समता श्रोतार्थालोकां कल्प्यन्यां जल गिरा दिए। भोजनान्ते आचमन्यं जलं सर्व्याम शुद्ध्यं ताम्बूलं पुंगीफलं। फूल ले लीजिए, प्रार्थना कर लीजिए फूल लेके। प्रार्थना कीजिए। ओ हरात बाहो वारणस्यां महोदर प्रसन्नो भमह्यं त्वं गौरीपुत्र नमस्तुते। ब्रह्माणि कमलेन्दु सौम्य वदना माहेश्वरी लीलया कौमारी रिपुदर्पसनासन करि चक्रायुध वैष्णवी बाराही घन घोर घर घर मुखे चैन्द्रे च वज्रायुधा चामुण्डा गणनाथ रुद्र सहिता रक्षन्तु नो मातर। मुखे ते ताम्बूलं नयन जुगले काज्वलिकला ललाटे काश्मीरा विलसति गले मौक्तिकलता स्फुरत् काञ्ची साटि पृथुरटि तटे हाटिकमयि भजामि स्वां गौरी नगपति किशोरी मभिलता। सर्वबाधा विमुक्तो धनदान सुदान्विता मनसो मत्प्रसादेन भविष्यन्ति न संशय। शरणागतीनार्थ परित्राण परायणे सर्वस्याते रे देवी नारायणी नमस्ते। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयश्रायणो देवी दुर्गे देवी नमस्तुते। अवामपति घोत स्मारिका देवी नमः प्रियंताम नमः। फिर फूल लीजिए, नवग्रह देवता से प्रार्थना कीजिए। ओं सूर्या सौर्यमतेन्दुरो च पदवीं सन्मङ्गलं मङ्गलं सद्बोधे च बुध गुरो च गोरखं शुक्रं सुखं संसने राहोर्बाहुबलं करोतु सततं केतु कुलस्योन्नति नित्यं प्रीतिकरा भवन्तु मम ते सर्वे न कुलग्रह। आयोषवेतं च तथा सुखं च धर्मार्थलाभं बहुपौत्रतां च शत्रुक्षयं राजसपूजितां च तोष्टाग्रहाक्षयमकरा भवन्तु। अपामुदे सूर्यानुग्रहमण्डल देवता पर्यन्तां नमः सुप्रसन्नो भव वरदो भव सर्वदा। प्रेम से बोली सूर्य नारायण भगवान की जय। जल गिरा के एक बार प्रणाम करके उठ जाइए। ओम संसक्राय नमः। धृत्रिमेधा स्वाहा प्रज्ञा सरस्वती मांगल्येषु प्रपूज्यन्ते सप्तेतागितमातरा। सप्तकृत मातृका देव्य नमः। ध्यान पुष्पम समर्पयामि। चावल वाला जो बिंदी है वहां छोड़ना है, हाँ वहीं छोड़ते जाना है सबके नाम से। चलिए लक्ष्मी जी के श्री के ध्यान के ओम मनसा काम मां को जीवाच सतमसी महि वसुना ब्रह्मण्य से मैं सरस्वत्याम सह ओम श्री नमः। ध्यान पुष्पम समर्पयामि। छोड़ दीजिए। फिर फूल ले लीजिए लक्ष्मी जी के ध्यान के लिए। ओम श्री सदे लक्ष्मी तपतन्याम बहोरात्रे पार्श्वेन चंद्राणि रूपवेशिनम व्यातम मयि निखाणाम ओम मयि खान सर्वलोकम मयि खान ओम लक्ष्मी नमः। लक्ष्मी ध्यान पुष्पम समर्पयामि। छोड़ दीजिए। फिर फूल लीजिए धृतिम के ध्यान की ओम भद्रम कर्णे भेषृणयाम देवा भद्रम वसे असिरैरङ्गैतुष्टुवागों व्रजसे मयि देव हितं यदाय। ओम धृते नमः। धृतिं ध्यान पुष्पं समर्पयामि। फूल छोड़ दीजिए। फिर फूल लीजिए मेधाय के ध्यान की ओम मेधा मे वरुणो दधातु मेधामग्निः प्रजापति मेधामग्निस्य वायुष्य मेधां धाता दधातु मे स्वाहा। ओम मेधाय नमः। मेधा ध्यान पुष्पं समर्पयामि। फिर फूल लीजिए स्वाहा के ध्यान के लिए। ओम स्वाम प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा चक्षुषे स्वाहा श्रोताय स्वाहा वाचसे स्वाहा मन से स्वाहा। स्वाहाय नमः। ध्यान पुष्पं समर्पयामि। फिर फूल ले लीजिए। प्रज्ञा ध्यान के लिए ओंगायम गो पृथ्वी क्रंदमी देवसंस मातराम पीड़ा पुरस्ताम प्रजस्वे ओम प्रज्ञा नमः। प्रज्ञा ध्यान पुष्पम समर्पयामि। सरस्वती के ध्यान कर लीजिए, फिर फूल ले लीजिए। ओम पावकान सरस्वते वाजे कृपाने बीजते यज्ञं व्यथो ददातो ओम सरस्वते नमः। सरस्वती ध्यान पुष्पम समर्पयामि। चलिए फिर फूल ले लिए, वरुण भगवान के ध्यान के लिए ओम तद्वायामि वरुणा वन्दमानो दासा से जजमानो वरुणेमानो वरुणे सुखं समानयाय प्रमोखे अस्मिन् कलशं सांगं सपरिवारं सायुधं सशक्तकं ध्यान पुष्पं समर्पयामि। पापति वरुणाय नमः। छोड़ दिए। हाँ चलिए अब जो है चार चार बार जल से स्नान कराइए। चार बार जल से स्नान कराइए। हरिओम हिरण्यवर्णां हरिणीं सुवर्णरथसज्जां चन्द्रां हिरण्मयी लक्ष्मीं जातवेदो मयावह तां मयावह जातवेदो लक्ष्मीमन्मगामनि व्यस्यामिरण्यमिन्द्यं सम्प्रसाणम् अस्मरुवां रथमध्यां हस्तेनाथ प्रबोधिनीं श्रियं देवीं उभयवैश्रमां देवी जुस्तां कांसोऽस्मितां हिरण्यप्रकारां मातरां ज्वलन्ते द्रवितां तर्पयन्ते पद्मे स्थितां पद्मवर्णां ताम्यहं भवे श्रियं चन्द्रां प्रभासां यस्वा ज्वलन्ते श्रियं लोके देवी जुष्टां उदारां शरणं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां निर्णयाति आदिवर्णे तपसोदियाता वनस्पते विछोद विल्लवदस्मलानि तपसानुदन्तो मायात्राशामनिषा कृतिमे ददातमे लक्ष्मीं नाशयाम्यमभूतमस्मर्त्यं च सर्वं निर्णुन्व्यग्र्यात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करे षडेमीश्वरीं सर्वभूतानां तामिह पभये श्रियं चंद्रां प्रभासमस्सा ज्वलन्तं श्रियं लोके देवजुषामदारां तां पद्मेवीं शरणं प्रपद्ये लक्षणार्थां वृणोमि आदित्यवर्णे तपसोदियात वनस्पते विच्छोद विल्लभदस्मलानि तपसानुदन्तो मायान्तरां लक्ष्मी सर्वार्थमे क्रियात् गन्धद्वारां द्वादशां पुष्टां करीश्वरे ईश्वरीं सर्वभूतानां तामेव भवे श्रियं मनसा कामा कोचि वाचा सतमसि महि पशूनां ब्रह्मण्यस्य मयि सरस्वतां सा कर्तमेन प्रजाभूतां मयि संभव कर्तुं श्रियं वासाय मे कुले मातरं पद्मालिनी आपश्यन्तु स्कन्दादि जिगृ पद्मे गृहे नीच देवी मातरं श्रियं वासाय मे कुले यात्रां पशुकर्णे पुष्टे पिंगलां पद्मालिनीं चन्द्रां हिरण्यलक्ष्मी जात वेदो मया वाद्राय कर्णेष्टं सुवर्णाय माल्ये सूर्यां हिरण्यलक्ष्मी लक्ष्मी जात वेदो मया वातां मया वा जात वेदो लक्ष्मीं पगाम्ने श्याम हिरण्यं बिन्दं कामसं पुरुषाणं यासूचि परतो भुक्ता जुयाजा मन्त्रं सुक्तं पञ्चसहस्रं च श्री काम सततं जवेद महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। चलिए फूल ले लीजिए, फूल लेके लक्ष्मी जी से प्रार्थना कर लीजिए। या सा पद्मासनस्था विपुलकटितटे पद्मपत्रायताक्षे गम्भीरावर्तनाभे स्तनन्नभृता शुभ्रवस्त्रोत्तरीया या लक्ष्मीर्दिव्यरूपेण मणगणघनिते स्नापिता हेमकुम्भे सा नित्यं पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता यद्गत्वेन भो देव्या पूजिता विधिमार्गतः कुर्वन्तो कार्यमखिलं निर्विघ्नं क्रतोद्भवम्। वाम शब्दकृतमातृका देव्ये नमः लक्ष्मी नमः प्रियन्तां नमः। स्वप्रसन्नो भव वरदो भव सर्वदा। चलिए फिर फूल ले लीजिए। देखिए इस साइड जो है चतुष्षष्ठी योगिनी देवी है, उनका ध्यान कीजिए। आवायामं देवी योगिनं परमेश्वरे योग्याभ्यासेन सन्तुष्टो परध्यान समन्वित चतुष्षष्ठे समाख्याता योगिन्यः प्रदा। चतुष्षष्ठी योगिन्ये नमः ध्यान पुष्पं समर्पयामि। ओम वाद्यो वाद्यं समर्पयामि हस्तोर्घं समर्पयामि मुखे आचमनं समर्पयामि सर्वांगे स्नानं समर्पयामि। हरि ओम वा ओं भू ओं भुवा ओं स्वाहा ओं नमस्ते रुद्रमन्नभूतो देखवे नमः बाहुभ्यामुक्ते नमः जाते रुद्रशिवा तनोरघोरा पापकासनी तया न सन्वा सन्तमया गिरिसन्ता विचाकसे जामि कोङ्गिरसन्तयते विवससवे शिवाङ्गि रुद्रकां कुर्माहि कोंसे हे पुरखं जगता शिवेन वचत्वा त्वा गिरिसा च वदामसि यथा नः सर्वेक्षकं सुमनाय सत्याय यद्यवोचदधिवक्ता प्रथमो दैव्यो। विकक अहे सर्वाञ्जान् भयान् सर्वात् यातु धान्यो धराचेः परासुवायसो असाम्रो अग्रभव्र सुमङ्गलः जे चैन गों रुद्राय वितो धृताः सहस्रसो वैखा गों हेडीमहे असौ वसवति नीलग्रीवो विलोहिता उतैनं गोपा अदसन्नजः सत्यो मृडयाति नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुते अथो ये अससत्वानो हन्तेभ्यो करन्नमः प्रमोक्षधनवनसभ्यो राखर्जामाया सते हस्तैकवः पराता भगवो वपः विजन्धनुः कवर्धिनो विशल्यो वाणवाउतायने निगन्धीयाते हेजुनुते बभूवते धनोतया स्मया परिभुजा परिते धन्वनो हे तस्मात् भगवानस्मै निदेहितं मायपदर्शकं सहस्रेऽग्निशिलशल्यानामुखा शिवो नः सुमना भव नमस्ते आयुधाय नाथताय शमयोवाभ्यां नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्कं मानो सन्तमुतमानो उषितं मानो व्यधिः पितरं मातरं मानः प्रियास्तन्नो रुद्ररीरिखा मानस्तोके तनये मानो आयुखमानो गोखुमानो अश्वेकरीरिखा मानो वीरान्द्रभामिनो विद्रमन्ता सदमित्वा हवामहे। तमामाग्रं सर्वदेवानां धूपोऽयं प्रतिगृह्यतां चन्द्रमा मनसो जाता चक्षुः सूर्यो अजायत श्रोतार्धवायुः प्राणस्य मुखादग्निरजायत। ओम वनस्पतिर्सोद्भूतो गण्डादगणोतमाक्रं सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् चन्द्रमा मनसो जाता चक्षुः सूर्यो अजायत श्रोतार्धवायुः मुखादग्निरजायत। हाथ धो लिए, हाथ धो के प्रसाद को छू दिए। हर्योमाणाभ्यायासेदन्तरिक्षगं शेषोऽध्योः समवृतता कृभ्यां भूमिर्दिशः श्रोतार्धधा लोका कल्पयन्या फलेन फलितं सर्वं त्रैलोक्यं सचराचरं तस्मा फलप्रदानेन पूर्णा सन्तु मनोरथ। भोजनान्ते याचमन्यं जलं समर्पयामि शुद्ध्यं ताम्बूलं पुङ्गिफलं दक्षिणाद्रव्यं समर्पयामि। हिरण्यगर्भः समवर्तताग्रे भूतजातः प्रतिलेखयासे सदाधार पृथिव्यामुदेव देवाय हविखा विधेम नमस्करोमि। हस्ते पुष्पादाय फूल ले लीजिए, फूल लेके क्षेत्रपाल देवता से प्रार्थना कीजिए कि क्षेत्रपाल देवता सभी क्षेत्रों से हमारी रक्षा होती रहे। ओम यम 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 यक्षरूपं दश दिशि वदनं भूमिकं पायमानं सं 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 संहारमूर्ति शिरमुकुटजटा शेखरं चन्द्रबिम्बं दं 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 दीप्तकार्यं विकृतं नखमुखं चोर्धरेखा कपालं पं पं पापनाशं प्रणत पशुपतिं क्षेत्रपालं नमामि। बं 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 वायुवेगं प्रलयपरिस्मितं ब्रह्मरूपं स्वरूपं खं खं खण्डहस्तं त्रिभुवननिलयं भास्करं भीमरूपं चं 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 चालयन्तीं चल चल चलितं चालितं भूतचक्रं मम मायरूपं प्रणत पशुपतिं क्षेत्रपालं नमामि। अपांपति अनेन कृतेन पूजनेन भूर्भुवः स्वः क्षेत्रपाल सहित अजरादि क्षेत्रपाल देवताः प्रियन्तां नमः। छोड़ दिए सामने। हाँ। दोनों जगह जल गिराइए एक बार। मंगलम भगवान विष्णु, मंगलम गरुड़ध्वजा, मंगलम पुंडरीकाक्ष, मंगलाय स्तड़ो हरे। नीचे जल गिरा करके संसक्राय नमः बोल के उठिए। संसक्राय नमः। आ जाइए अपना आसन पर। फूल ले लीजिए, फूल लेकर के उधर वाले के ध्यान कीजिए। चतुष्षष्टि योगिनी देवी उधर है। गावाह्याम देवी योगिनां परमेश्वरे योगाभ्यासेन संतुष्ट परध्यान समन्विता चतुष्षष्टि समाख्याता योगिनी वरप्रदा। चतुष्षष्टि योगिनी नमः। ध्यान पुष्पम समर्पयामि। चलिए चार बार जल वहां गिराइए, चार बार वहां कलश पे। ओम वाद्यो वाद्यम समर्पयामि। हलो ॐ सिंहादुत्थाय कोपाद्य धधड़ धड़ घराधामना भवानी शत्रूणां सत्रपाते तड़ति तड़तड़ातो त्रलयन्ते शिरांसि तेषां रक्त पिबन्ति घुघुट घुट घुटा घोटयन्ति पिशाचान् तृप्तां तृप्त दस्यन्ते खखल खल खला शाम्भवी न पुनातो यद्गत्वेन भो देव्या पूजिता विधिमार्गता कुर्वन्तु कार्यमखिलं निर्विघ्नं क्रतोद्भवम्। चतुष्षष्टि योगिन्ये नमः प्रियन्तां नमः। सौप्रसन्नो भव वरदो भव सर्वदा। एक बार जल गिरा दिए। मंगलम भगवान विष्णु मंगलम गरुड़ध्वजा मंगलम पुंडरीकाक्ष मंगलाय स्तनो हरि। फिर फूल ले लीजिए, विष्णु भगवान के ध्यान कर लीजिए। विष्णु भगवान के ध्यान कर लीजिए। ओम नहि अस्पश्यमिदमन्यास्माद् वैश्वानरः एतारम् अग्नेः एने मध्युत्रा अमर्ते वैश्वानरः क्षेत्रजित्याय देवः। शान्ताकारं भुजगसेनं पद्मनाभं सुरेश्वरं विश्वाधारं गगनसदृशं मेघवर्णं सुवाङ्गं लक्ष्मीकान्तं कमलनयनं योगवन्द्यानगम्यं वंदे विष्णु भवरणं सर्वलोकैकनाथनं श्री विष्णुवे नमः। ध्यान पुष्पं समर्पयामि। चलिए चार बार ओम हरिः ओम सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद सहभूमिगुं सदसाङ्गुलं पुरुष एवेदगुं स्रवं जजभूतं जजभाव्यं होतामृतशेषान् यदन्येनाधिरोहति एतावान् स महिमातो जायान् स पुरुषः। पादोऽस्य विश्वाभूतानि त्रिपादस्य मृतं दिवि त्रिपादोर्बहुदयत पुरुषः पादोऽसेह भवत् पुनः ततो विक्रम सरे अभिततो विराट जायत विराजो अधिपुरुषः स जातो अतरिचिता तस्मात् भूमिमथो पुरः तस्मात् ज्ञातसर्वोत्तरिच संवृतं पृखजाजयं पशोचा चक्रे वायव्यानारण्या ग्राम्या स एतस्मात् ज्ञातसर्वोत्तरिच सामानि जगिरे छन्दा जगिरे तस्मात् तस्मात् जाताय जावयः तं यज्ञं बहर्षि प्रोक्षाण पुरुषं जातमकृतः तेन देवाय यजन्त साध्यारिकस्य यत् पुरुषं कतिधा व्यकल्पयन्यामुखं किमस्यासीत् किं बाहो किमोरुपादाउचते ब्राह्मणो समुखमासीत् बाहो राजन्याः कृतः उरोर्ध्वैस्य पद्भ्यां गं शूद्रो वजायत चन्द्रमा मनसो जात जगहो सूर्यो वजायत श्रोताद् वायुः च मुखादग्निरजायत नाभ्यायासेदन्तरिक्षगां शेषोऽध्योः समवृततां पृथिव्यां भूमिर्दिशा तथा लोकामकल्पयन्या यत्पुरुषेण हविका देवाय तन्पता वसन्तो सासेदाजं ग्रीष्ममिदमा शरदपि सप्तस्यासन् पर्दते सप्तसमिधा कृताः देवाय उधन् तन्वानाय वधन् पुरुषं वसं मा जग्नेन जगमयन्त देवास्तानि धर्माणि प्रथमान्यासन्यते हनाकं महिमान सचन्द्र यत्र पूर्वे साध्याः सन्ति देवाः। चलिए प्रसाद लगा दीजिए, हाथ लगा दीजिए, प्रसाद लगा हुआ है। हरि ओम मानाभ्यायासेदन्तरिक्षगं शेषोऽध्योः श्रोत्रा तथा लोका अकल्पयन्या फलेन फलितं सर्वं त्रैलोक्यं सचराचरं तस्मा फलप्रदानेन पूर्णा सन्तु मनोरथा। भोजनान्ते आचमन्यं जल गिरा दिए। भोजनान्ते आचमन्यं जलं समर्पयामि। शुद्ध्यं ताम्बूलं पुङ्गीफलं दक्षिणाद्रव्यं समर्पयामि। फूल लीजिए, फूल लेके हाथ जोड़ के प्रार्थना कीजिए विष्णु भगवान से। ओम शशंख चक्रम सकरेत कुंडलम सपेत्र वस्त्रम सरसिरुहेक्षा सहार वस्तल कौस्तुभं श्रियं नमामि विघ्नेश्वर पाद पंकजम्। ओम यं व्याक्षरोपं दश दिशि वदनं भूमिकम्पायनं तेरां देवी गणाधिचतवृत्तिः गुरवे पञ्चसाकारं पञ्चकोशं भृगुं तथा वन्दे धनुषाकारं सर्वकारं दुब्रावे हेतुं च ध्वजाकारं मण्डलाचे कर्ते नमः। वंशी विभूषित करा नवनीरदाभाद्वीताम्बरा दुर्राद्रोजात् पूर्णेन्दुसुन्दरमुखारविन्द्रेता कृष्णात् परं किं भवेत् तदहं न जाने कृष्ण त्वदीय पदपङ्कज पञ्जरान्ते अद्यैव मे विशतमानसराजहंस प्राणान्वयान् सम्यक् वित्ते कंठाविरोधन विधो स्मरणं कुतस्ते। फूल ले लीजिए, फूल लेके दुर्गा जी के ध्यान के लिए, लक्ष्मी जी के, सरस्वती जी के ध्यान कर लिए। ॐ खड्गं चक्रगदेशो चापपरिघां शूलं भुसुण्डं शिरा शङ्खं सन्दधतीं करश्रीनयनां सर्वाङ्गभूषावृतां नीलास्मधुतिमास्य पाददशकां सेवे महाकालिका यामास्तस्य पिते हरो कमलजो हन्तो मधुं कैठवम् आच्छास्रकपरशुङ्गदेशु कुलिशं पद्मं धनुष्कुण्डिकां दण्डां शक्तिमसिं च चर्मजलजां घण्टासुराभाजनां शूलां पाशसुदर्शने च ददते हस्ते प्रसन्नाननां सेवे सर्वे ममार्नि महालक्ष्मी सरोजस्थिता घण्टाशूलहलानि शङ्खमुसल चक्रं धनुसायकां हस्तार्धर्यदतिं गणासविलसचेष्टामशूल्यप्रभा गौरी देहसमुद्भवां त्रिजगत माधारभूतां महापूर्वामत्र सरस्वती मनुभजे संवादिदैत्यार्दिन। महाकाली महालक्ष्मी महासरस्वती नमः त्रिगुणात्मिकाय नमः त्रिपुर सुंदरी नमः ध्यान पुष्पं समर्पयामि। माता को छोड़ दिया। जय भगवती देवी नमो जय पाप विनाशिनी बहुफलदे जय शुम्भ निशुम्भ कपाल धरे प्रणमामि तु देवी नरार्ते हरे। जय चंद्र दिवाकर नेत्रधरे जय पावक भूषित वक्त्रवरे जय भैरव देह निलेन पर जय अंधक दैत्य विशोषकरे जय महिष विमर्दिन शूलकरे जय लोक समस्तक पाप हरे। जय देवी। पितामह विष्णुनुते जय भास्कर शक्र बनते जय षण्मुख सायुध ईशनुते जय सागर गामिनी शम्भुनुते जय दुःख दरिद्र विनाशकरे जय पुत्र कलत्र विवृद्धिकरे जय देवी समस्त शरीर धरे जय नाक विदर्शिन दुःखहरे जय व्याधि विनाशिनि मोक्ष करे जय वाञ्छितदायिनि सिद्धिवरे। एतद्व्यासकृतं स्तोत्रं यः पठेन्यतः शुचि ग्रीवा शुद्धभावेन प्रीता भगवती सदा। ॐ वनस्पतिर्सोद्भूतो गन्धाद् गन्धोत्तमा आग्रेय सर्वदेवानां धूपोऽयं प्रतिगृह्यतामः। ॐ चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्राद्वायुषप्राणसमुखादग्निरजायत। चंद्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्राद्वायुषप्राणसमुखादग्निरजायत। वनस्पतिरसदूतो गन्धाढो गन्धोत्तमाग्रं सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। चलिए हाथ धो दीजिए, लगा करके हाथ धो लीजिए। प्रसाद सब छू दिए। चलिए नाव्यायासे तंत्रिकं सृष्टो श्रोत्रा तथा लोकान् कल्पयन् फलेन फलितम्। ॐ कण्ठे। यस्य विराजते हि करलं शिरसे च मन्दाकिनी वामाङ्गे गिरिराजराजतनया जाया भवानी सती नन्दे स्कन्दगणाधिराजसहितं श्रीविश्वनाथं प्रभो काशी मन्दिरसंस्थितोऽखिलगुरुं ध्येयं सदा मङ्गलम्। ॐ करचरणकृतं वा कायजं कर्मजं वा श्रवणैनिजं वा मानसं वा पराधं वेतं वेतं वा सर्वमेतं क्षमस्य। जय जय करुणाधे श्री महादेव शंभो नमः पार्वती पते नमः। ध्यान पुष्पं समर्पयामि। उसी तरह जल से 4 बार जो है स्नान कराइए भगवान को सामने। ओम पादेवादिं समर्पयामि हस्तर्घं समर्पयामि मुखे आजं समर्पयामि सर्वांगे समर्पयामि सर्वांग स्नानं समर्पयामि पंचामृत स्नानं। पंचामृत चले। ओं पंचनद्या सरस्वतीम अभयन्तु स्रोतसा सरस्वती पंचदासो देशे भवत्सरितः। ओम सुतबाला सर्वसुतबाला मणिबालसया स्विना श्वेता श्वेताक्षरुणसे रुद्राय वसुपते कर्णाजा मावलिता रुद्राण भवरूपाः पार्जन्याः। खाली शंकर जी का वस्त्र दे दीजिए, शंकर जी और पार्वती जी, बाकी लोग को वस्त्र देने की जरूरत नहीं है। पीछे बढ़ी, हाँ चलिए। अब जो है रोड़ी अथी रोड़ी छोड़ के पीला चंदन उनको लगाइए, पीले रोड़ी छोड़ के सारा चीज चढ़ा दीजिए। शंकर जी पार्वती जी का सिंदूर लगा दीजिए, रोड़ी नहीं वो पीला चंदन है ना, पीला चंदन ये रहा। ओम गाम गंधर्वाग्रम समो सोमो राजा विद्वान राजा विद्वान मुच्यते। ओम अवीरम च गुलालम च शोभा चंदन में बचा वीरेणार्चितो देवायता शांते प्रयक्ष में। ओम अक्षन्नमी मदन पार्वती जी पर, हाँ चावल सब पर। ओम अक्षन्नमी मदन तद प्रियाधोगतस्तो स्वभानो प्राणविष्टयामति ज्योतिर्मिन्द्रते हरे अक्षतान समर्पयामि। पुष्पान पुष्पमाल्यानो मुखदे प्रथमोद्भम सबते प्रदुबरे स्ववसेतरे बेरुधा पारिश्लवः। ओम मुखदे प्रथमोद्भम सबते प्रदुबरे स्ववसेतरे बेरुधा पारिश्लवः। पुष्पान पुष्पमाल्यान समर्पयामि। दुर्वांकुरान ओम कांडात कांडात दुभि ओम कांडात कांडात वरोरं देवर्ग परिसरे वांदुर्वे प्रतिसहस्रेण सतेन च त्रिदलं त्रिगुणाकारं त्रिनेत्रं चतुर्यायुधं त्रिजनं पापसंकारं बेलपत्रं शिवार्पणं काशीवासनिवासी च कालभैरवदिपूजनं प्रयागे माघमासे च बेलपत्रं शिवार्पणं मछिद्रे बिल्वपत्रस्य कोमलस्य पूजनं कोटिकन्या महादानं बेलपत्रं शिवार्पणं। नमः संभवाय च मयोभवाय च नमः शंकराय च महेश्वराय च नमः शिवाय च शिवतराय च। त्र्यंबकं जजामहे सुगन्धिं पुष्टिवर्धनमुर्वारुकमिव वन्दनान् मृत्योः मृदात्। वहीं रख दीजिए। नाभ्यायासी चंद्रिकं शिष्णो देवसं श्रोतार्थालोकां कल्व्यन्य फूल ले लिए, प्रार्थना कर लिए। वंदे देव उमापतिं सुरगुरुं वंदे जगत्कारिणं वंदे वर्णगभूषणं मृगधरं वंदे वसूनापतिं वंदे सूर्यशशाङ्कवैनिनयनं वंदे मुकुन्दं प्रियं वंदे भक्तजनाश्रयं च वरदं वंदे शिवं शङ्करम्। असि आत्मा त्वं गिरिजामतिं सहचरा प्राणशरीरं देहं पूजा ते विषयोपभोगरचनां निद्रा समाधिस्थिता संचारापणय प्रदक्षिण वेदे स्तोत्राणि सर्वगिर सर्वात् कर्म करोमि तदखिलं शम्भो तवाराधनं करचरणकृतं वा कायजं कर्मजं वा श्रवणैनजं वा मानसं वा पराधं वेदं वेदं वा सर्वमेतं क्षमस्व। जय जय करुणादय श्री महादेव शम्भो नमः पार्वतीपते नमः। ध्यान पुष्पं समर्पयामि। हर हर महादेव शम्भो। आनंदे नमः रत्नसारे नमः चंद्रमा मनसो जात चक्षुः सूर्यो अजायत श्रोतार्धवायुसुराणश मुखादग्निरजायत कर्पूरे गौरं करुणावतारं संसारसारं भुजगेन्द्रहार सदा वसन्त हृदयारविन्दे भवं भवानी सहितं नमामि। जय अम्बे गौरी मैया जय श्यामा गौरी मैया जय आनंद करनी तुमको निस दिन ध्यावत मैया जी को सदा मनावत हरि ब्रह्मा शिवरी। ओम जय अम्बे गौरी मांग सिंदूर विराजत टीको मृग मद को मैया टीको मृग मद को उज्ज्वल से दो नैना निर्मल से दो नैना चंद्र बदननी को। ओम जय अम्बे गौरी कनक समान कलेवर रक्तांबर राजे मैया रक्तांबर राजे रक्त पुष्प गलमाला लाल फूल गलमाला कंठन पर साजे। ओम जय अम्बे गौरी के हरि वाहन राजत कड़ग कपरधारी मैया कड़ग कपरधारी सुर नर मुनि जन सेवत सुर नर मुनि जन सेवत तिनके दुख हारी। ओम जय अम्बे गौरी कानन कुंडल शोभित नासा गृह। सोम सोम विदारे महिषासुर घाती मैया महिषासुर घाती धूम्र विलोचन नैना मधुर विलोचन नैना निसदिन मदमाती ओम जय अम्बे गौरी चण्ड मुण्ड संहारे सोनित बीज हरे मैया सोनित बीज हरे मधु कैटभ दो मारे मधु कैटभ दो मारे सुर भयहीन करे ओम जय अम्बे गौरी ब्रह्मानी रुद्रानी तुम कमला रानी मैया तुम कमला रानी आगम निगम बखाने आगम निगम बखाने तुम शिव पटरानी ओम जय अम्बे गौरी 64 योग निगावत नृत्य करत भैरव मैया नृत्य करत भैरव बाजत ताल मृदंगा बाजत ढोल मृदंगा और बाजत डमरू जय जय अम्बे गौरी तुम ही जग की माता तुम ही हो भरता मैया तुम ही हो भरता भक्तन के दुख हरता भक्तन के दुख हरता सुख संपत्ति करता ओम जय अम्बे गौरी भुजाचार अति शोभित बर मुद्राधारी मैया बर मुद्रा धारे मन वांछित फल पावत मन इच्छा फल पावत सेवत नर नारी ओम जय अम्बे गौरी कांचन थाल विराजत अगर कपूर भाति मैया अगर कपूर भाति श्रीमाल के तुम राजत इस मंडप विराजत कोटि रतन ज्योति ओम जय अम्बे ओम जय अम्बे गौरी मैया जय श्याम मैया जय आनंद करनी मैया जय संकट हरनी मैया जय रिधि सिद्धि करनी मैया जय लक्ष्मी भरनी तुमको निस दिन ध्यावत मैया जी को सब दिन सेवत हरि ब्रह्मा शिव ओम जय अम्बे गौरी कर्पूर गौरम करुणावतारम संसार सारम भुजगेन्द्रहारम सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। सर्वमंगल मांगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायणी नमस्ते। शरणागत दीनार्थ परित्रायण परायणे सर्वस्याति हरे देवी नारायणी नमस्तुते। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयस्रायणो देवी दुर्गे देवी नमस्तुते। की जय। जल घुमा गिरा दीजिए। हम जले सिद्धि करण देवादि वंदन पुष्पेदि वंदनम आत्मादाम वंदनम 3 बार। माता कार्तिक जी देवादि वंदनम। देवादिवन्दनं देवादिवन्दनं। हरि ओम जगनेन जगमयन्त देवास्थानि धर्माणि प्रथमान्य सान्यते हनाकं महिमान हसर्पूर्वेशाद्या सन्ति देवाः। हरि ओम राजाधिराजाय प्रसय सायने नमो वयं वैश्रमणाय कुर्महे समे कामान् काम कामाय मह्यं कामेश्वरो वैश्रवणधातु कुबेराय वैश्रवणाय महाराजाधिराजाय नमः। सुमन सुगन्धे देवोषुहे सुमन सुबोध सुजान पुष्पांजलि अर्पण करो हे मातु करो स्वीकार। तमेव माता च पिता तमेव तमेव बन्धु च सखा तमेव तमेव विद्या द्रविणं तमेव तमेव सर्वं मम देव देव। पापोऽहं पापकर्माहं पापात्मा पाप संभवत्राय मम पुण्डरीकाक्ष सर्वापरोरि मन्त्रेणं क्रियायिनं भक्तेनं सुरेश्वरं वेदभूतं मया देव परिपूर्णं ददस्तु मे। यदक्षरं पदभ्रष्टं मात्राहीनं च यद्वेत क्षमतां देव प्रसीद परमेश्वरि। गतं दुःखं गतं पापं गतं दारिद्र्यमेव च आगता सुख संपत्ति पुण्योऽहं तव दर्शनात्। तीन परिक्रमा के लिए हे निर्धान दुर्गास्थान गंगनेते खागों सदृण विधर्माणि तन्मसि यानि गणचो वाणि जन्मान्तर्गिजानि तानि तानि विनश्यन्ति प्रदक्षिणां पदे पदे।